विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं लौहित्या कथं लौहित्या वशनिशम् विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं ओ गङ्गे कथं नु गङ्गे वशनिशम् नैतिकतां प्रस्फलितां मानवतां चाधोगतां प्रेक्ष्याभिर्लज्जं प्रवाहकथम् विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं ओ गङ्गे कथं नु गङ्गे वशनिशम् अक्षररहिते लक्ष्यमानि तिमिरन्नजने मौनं च कुटस्थं निद्रीणे व्यक्तो यदि स्याद्व्यक्तिवादः क्षमजुभूयः व्यक्तित्वहीनः कस्मात् न प्रध्वंससि स्रस्तजनान् सहस्रवर्षे ऐतिह्युदीरिते च मन्त्रैः पुनः पङ्गुमानवं सुसङ्ग्रामिकं सर्वोग्रगमं करोषि न किमर्थम् विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं लौहित्या कथं लौहित्या वशनिशम् यदि ब्राह्मणपुत्र तत्पितृत्वं किल नाम मात्रं त्वं यदि जहन्नन्दिनी तत्पितृत्वं किल नाम मात्रं नो चेत् न प्राणेषु प्रेरणा कथम् उन्मत्तधरां कुरुक्षेत्ररूपां उन्मत्तधरां कुरुक्षेत्ररूपाम् आलिङ्ग्य घोरं च निद्रायमाणं भीष्मशमं न जस्रवीरं जगोरोयसि कथम् विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं लौहित्या कथं लौहित्या वशनिशम् विस्तीर्णप्रतिरे अशङ्ख्यनिकृते आकारेऽपि निःशब्दनिस्पृहं ओ गङ्गे कथं नु गङ्गे वशनिशम् बोले